नमो नमः। इदानीं वयं राष्ट्रियशिक्षानीति 2020 मध्ये शिक्षकाणां विषये किं लिखितमस्ति पश्यामः। वास्तविकरूपेण शिक्षकाः एव बालकानां भविष्यं निरूपयति। अतः ते अस्माकं राष्ट्रस्य भविष्यमपि निर्माति। अतः एतेषाम् उदात्त योगदानस्य कारणेनैव भारतस्य समाजे शिक्षकाः अधिकसम्मानितसदस्याः सन्ति। अतः सर्वोत्तमविद्वानेव शिक्षकः भवितुम् अर्हति। विद्यार्थीनां कृते ज्ञानस्य कौशलस्य नैतिकमूल्यस्य च सर्वोत्तमतया संक्रमणार्थं समाजः शिक्षकाणां कृते गुरूणां कृते अपेक्षितानि सर्वाणि संसाधनानि प्रददाति। अध्यापकशिक्षायाः गुणवत्ता वृत्तिः पदानि सर्वनियमः शिक्षकाणाम् अधिकारिकी स्थितिः च यथा स्यात् तथा नास्ति। अस्माकं बालकानां देशस्य च कृते उत्तमः भविष्यः निर्मिष्यतुं शिक्षकाणां कृते प्रेरणा सर्वविकारणं च अपेक्षितम् अस्ति। प्रवेशपदस्थापनश्च उत्कृष्टाः विद्यार्थिनः एव विशेषतः ग्रामीणक्षेत्रः शिक्षकव्यवस्थायै प्रवेशं प्राप्तुयुः इति सुनिश्चितायाः एका उत्कृष्टः एकीकृत चतुर्वर्षीयः बीडी कार्यक्रमः अध्यापनार्थं समुचितसंस्थायां योग्यतानुगुणं छात्रवृत्तिः सम्पूर्णे देशे स्थापयिष्यते। उत्कृष्टशिक्षकेभ्यः ग्रामीणक्षेत्रेषु शिक्षककार्यार्थं प्रोत्साहनं प्रदास्यते। विशेषतः यत्र शिक्षकाणां न्यूनता विद्यते उत्कृष्टशिक्षकाणाम् आवश्यकता च विद्यते। अथवा ग्रामीणक्षेत्रेषु निवासाय आवासव्यये वृद्धिः भविष्यति। शिक्षकसमाजयोः मध्ये सम्बन्धस्थापनार्थं भवेत् तथा स्वसमाजेन सह आत्मीयता स्यात्। येन विद्यार्थिभ्यः आदर्शव्यक्तित्वस्य शैक्षिकवातावरणस्य प्राप्तिः भवेत्। एवं रूपेण राष्ट्रियशिक्षानीतेः शिक्षकाणां विषये वर्णितम् अस्ति। धन्यवादः।